श्रीशाय नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् इदानीम् अग्रिमसूत्रं वर्तते सुपः इति। सुपः सत्यं खलु? तदेव सूत्रं। सुपः इति सूत्रं वर्तते। सुपः इति सूत्रस्य अयमर्थः सुपः त्रीणि वचनानि एकशः एकवचन द्विवचन बहुवचन संज्ञानि स्युः इति। सुपः इति इदं सूत्रम् एकपदात्मकं सूत्रं वर्तते। सुपः इत्युक्ते सुप् इति प्रत्याहारः। सुप् इति प्रत्याहारः अर्थात् सु औजस् इत्यत्र विद्यमान सु इति स्वीकृत्य नि ओ सुप् इत्यत्र विद्यमान पकारः तथा च सुप् नाम प्रत्याहारः। तस्मिन् एकविंशतिप्रत्ययाः अन्तर्भवन्ति। ते सुपः इति कथ्यन्ते। अत्र सुपः इति षष्ठी एकवचनं वर्तते। एवमेव अपरं सूत्रं वर्तते तान्येकवचन द्विवचन बहुवचनान्येकशः इति किञ्चित् सूत्रं वर्तते। तस्मात् सूत्रात् एकवचन द्विवचन बहुवचनानि एकशः इति पदानि अनुवृत्तानि। एकवचन द्विवचन बहुवचनानि एवं एकशः इति पदद्वयम् अनुवृत्तं वर्तते। एकशः इत्यस्य एकैकस्य इत्यभिप्रायः। एवमेव तिङः त्रीणि इत्यादि सूत्रं वर्तते। तिङः त्रीणि इत्यादि सूत्रं वर्तते। तस्मात् सूत्रात् त्रीणि इति अनुवृत्तं भवति। तथा च सुपः इत्यनेन अन्वयं प्राप्नोति। सुपः इत्यनेन अन्वयं प्राप्नोति। तथा च सूत्रार्थः एवं सम्पद्यते। सुपः इति सूत्रे वर्तते त्रीणि इति अनुवृत्तं वर्तते। वचनानि इत्यपि अनुवृत्तं वर्तते। एकशः इत्यपि अनुवृत्तं वर्तते। तथा च सुपः त्रीणि वचनानि एकशः एकवचन द्विवचन बहुवचन संज्ञानि स्युः इत्यर्थः। अर्थात् सुपः त्रीणि नाम सु औजस् इति त्रीणि। एवमेव अम् औषस् इति त्रीणि। एते प्रत्ययाः एकैकशः अर्थात् एकस्य एकवचनम् इति संज्ञा, द्वितीयस्य द्विवचनमिति, तृतीयस्य बहुवचनमिति। तथा च सु इत्यस्य एकवचनं, औ इत्यस्य द्विवचनं, एवं जस् इत्यस्य बहुवचनम् इति संज्ञा भवति इत्यभिप्रायः। एवम् अवगतं खलु? अवगतं वा? अनन्तरम् इदानीं किं भवति? तत्र राम इति वर्तते। राम इत्यवस्थायाम् अस्माकं इदानीं श्रूयते? इदानीं राम इत्यस्ति।
राम इत्यस्य प्रयोगः कदा भवति इत्युक्ते सुबन्ते तावत् तस्य प्रयोगः भवति। सुप्रत्ययः यदा भवति तदा प्रयोगार्हः भवति शब्दः रामः इति शब्दः। केवलं राम इति प्रातिपदिकं भवति चेत् तस्य प्रयोगः नास्ति, तस्य प्रयोग अर्हत्वं नास्ति इत्यभिप्रायः। तथा च राम इत्यस्य सुप्रत्ययः भवति। इदानीम् अस्माकं प्रथमाविभक्तौ तत्र प्रथमाविभक्तौ रामः इति वक्तव्यम् अस्माकं। एकः रामः इति, तदा कः प्रत्ययः आगच्छति इत्युक्ते तत्र प्रथमाविभक्तिप्रत्ययः आगच्छति। तत्रापि प्रथमाविभक्तौ कः प्रत्ययः? प्रथमाविभक्तौ प्रत्ययस्त्रयं वर्तते। तत्र त्रिप्रत्ययाः वर्तन्ते। सु औ जस् इति प्रथमाविभक्तिप्रत्ययाः एते। तत्रापि कः भवति इति आकाङ्क्षायां तत्र वक्ति द्वेकयोर्द्विवचनैकवचने इति। द्वेकयोः द्विवचनैकवचने इति। द्वेकयोः द्विवचनैकवचने इति इदं द्विपदात्मकं सूत्रं वर्तते। द्विपदात्मकं सूत्रं वर्तते इदं सूत्रं। तथा च अत्र सूत्रार्थः एवं भवति, द्वित्वैकत्वयोः एते स्तः इति। द्वेकयोः द्विवचनैकवचने इति द्विपदात्मकं सूत्रं वर्तते। द्वि एक इति मिलित्वा तदनन्तरं बहुवचनमपि भवति। द्वि इत्युक्ते द्वित्वं, द्वि इत्युक्ते द्वित्वं, एक इत्युक्ते एकत्वम्। अत्र द्वि इति शब्दः वर्तते, एवं एक इति शब्दः वर्तते। द्वि एवं एक इत्यत्र विद्यमानशब्दस्य अर्थः कः इत्युक्ते द्वि इत्यस्य द्वित्वम् अर्थः, द्वित्वं संख्या। एवं एक इत्युक्ते एकत्वम् अर्थः। अर्थात् अत्र एकत्वं द्वित्वम् इति तत्र किं कृतं वर्तते इत्युक्ते भावप्रधाननिर्देशः कृतः वर्तते। भावप्रधाननिर्देशः इति वक्ति। यत्र द्वि इत्युक्ते द्वित्वस्य ग्रहणं भवति तत्र भावप्रधाननिर्देशः इत्यभिप्रायः। तथा च अत्र द्वित्व एकत्व इत्यस्य विवक्षा भवति। तथा च द्वित्व एकत्व इत्यस्ति। द्वित्वं भवति चेत् तदा द्विवचनप्रत्ययः भवति। एकत्वविवक्षा भवति चेत् एकवचनप्रत्ययः भवति इत्यभिप्रायः। अवगतं वा? यदा तावत् द्वौ रामौ वर्तेते तदा द्वित्व अर्थात् द्वित्वसंख्यायाः विवक्षा सत्वात् तत्र द्विवचनप्रत्ययः भवति। यदा एकस्यैव रामस्य विवक्षा वर्तते तदा एकवचनप्रत्ययः भवति। तथा च अत्र इदानीं प्रकृते तावत् एकः रामः इति विवक्षा वर्तते। तत्र प्रथमाविभक्तिप्रत्ययः एकवचनप्रत्ययः नाम सु इति प्रत्ययः भवति इत्यभिप्रायः। तथा च सूत्रार्थः एवं भवति। सूत्रार्थः एवं पदार्थे द्वित्वसंख्या यदि विवक्ष्यते तदा द्विवचनप्रत्ययः, पदार्थे यदि एकत्वसंख्या विवक्ष्यते तदा एकवचनप्रत्ययः भवति इत्यभिप्रायः। एवम् अवगतं खलु? तथा च इदानीं राम सु इत्यस्ति। राम सु इति सुप्रत्ययः भवति। राम सु इत्यवस्थायां तत्र किं भवति? सु इत्यत्र विद्यमान उकारः सकारोत्तर उकारः उपदेशे अजनुनासिक इत् इति सूत्रेण तत्र इत्संज्ञा भवति। इत्संज्ञायां सत्यां तस्य लोपः इति लोपः भवति।
तथा च राम स इत्येव तिष्ठति राम स इति राम स इत्यवस्थायां रामस् इत्यस्ति तदा पूर्वमेव आगतं विसर्गसन्धौ आगतं वर्तते सूत्रं ससजुषोरुः इति ससजुषोरुः इति तत्र किं भवति ऋत्वम् आगच्छति तदा ऋत्वम् आगच्छति चेत् अनन्तरं किं भवति तत्र ऋत्वस्य विसर्गः भवति ऋत्वस्य विसर्गः केन सूत्रेण भवति इत्युक्ते तत्र करवसानयोः विसर्जनीयः इति सूत्रेण किं भवति विसर्गः भवति तत्र परन्तु अत्र किम् उक्तं वर्तते खरि अवसाने च ऋत्वस्य विसर्गः इति खरि अवसाने च ऋत्वस्य विसर्गः इत्युक्ते रामर् इत्यत्र परे कर्वर्णः नास्ति इति कृत्वा तत्र ऋत्वं न भवति परन्तु अवसानं वर्तते अत्र शृण्वन्तु अवसानं वर्तते तर्हि अवसानं नाम किम् इति प्रश्नः जायते तदर्थम् अवसानसंज्ञाविधायकं सूत्रं वक्ति विरामोऽवसानम् इति विरामः अवसानम् इति द्विपदात्मकं सूत्रमिदम् अत्र विरामः इत्यस्य विग्रहवाक्यम् एवं भवति विरम्यते अस्मिन् इति विरामः इति विरम्यते अस्मिन् इति विरामः अर्थात् यस्य वर्णस्य उच्चारणे किमपि न भवति अपरस्य वर्णस्य उच्चारणं न भवति चेत् सः विरामः इति कथ्यते सः विरामः अर्थात् विरामः नाम अग्रे इदानीं राम इति वदामः राम इत्यत्र मकारोत्तर अकारः वर्तते तस्मात् परे शून्यं किमपि नास्ति अकारादुत्तरे शून्यं वर्तते तदेव तस्यैव शून्यस्यैव विराम इति संज्ञा भवति तथा च वर्णानाम् अभावः अवसानसंज्ञः स्यात् इति वर्णानाम् अभावः यत्र वर्णानां शून्यत्वं भवति अभावः भवति तस्यैव किं भवति अवसान इति संज्ञा भवति इत्यभिप्रायः तथा च इदानीं रामर् इत्यत्र ऋ इति ऋत्वं वर्तते तस्मात् परे किमपि कोऽपि वर्णः वर्तते वा नास्ति वर्णः तथा च अवसानं वर्तते इत्यभिप्रायः तथा च तत्र करवसानयोः इत्युक्तत्वात् कर्वर्णस्य अभावेपि अवसानस्य सत्वात् तत्र ऋत्वस्य विसर्गः भवति इत्यभिप्रायः अवगतं वा एवम् अभिप्रायः भवति तथा च तत्र विसर्गः भवति तदा रामः इति रूपं सम्पद्यते रामः इति रूपं भवति समीचीनं वा अलं वा इतोपि पाठः कर्तव्यः वा कर्तुं शक्यते भवन्तः इदानीं पूर्वतनचिन्तनमेव नोक्तवन्तः यदि अहं करोमि चेत् अग्रे गमिष्यति पाठः परन्तु चिन्तनं तथैव तिष्ठति खलु एतावदलं खलु भवतु श्वः कुर्मः पुनः भवतु शुभरात्रिः सर्वेषां शुभरात्रि